नमस्कारः स्वागतमत्र भवतां सर्वेषामस्मिन् संस्कृतवार्ता प्रसारणे अहमस्मि ज्योतिः सम्प्रति अद्यतनवार्ताः गतदिने राष्ट्रपति भवने शास्त्रीय भाषा क्षेत्रे प्रथित यशसां विदुषां बहुमानार्थं राष्ट्रपति सम्मान प्रमाणपत्र समारोहः समुपकल्पितः वर्तमान शताब्दस्य चतुर्दश वर्षार्थं संस्कृत भाषायै चतुर्दश विद्वांसः एकः अन्ताराष्ट्रिय विद्वान् च सम्मानिताः सममेव प्राकृत भाषायै एको विद्वान् अरबी भाषार्थं विद्वद्वयं फारसी भाषार्थं एका विदुषी च अपि राष्ट्रपति सम्मान प्रमाणपत्र प्रदानेन बहुमानिताः वृत्तमिदं अस्मदीया वार्ताहरा मंगला कवठेकरः सूचयति शासनस्य मानव संसाधन विकास मन्त्रालयेन गतशताब्दे अष्टपञ्चाशत्तम वर्षात् प्रभृति प्रतिवर्षं प्रवर्त्यते इयं योजना अनया साकमेव युव विद्वांसः सम्मानयितुं मन्त्रालयेन वार्षिकी महर्षि बादरायण व्यास सम्मान योजनापि वर्तमान शताब्दे द्वितीय वर्षतः आरब्धास्ति तदधीनम् अद्य संस्कृत भाषायाः चत्वारः युव विद्वांसः अरबी फारसी भाषयोः प्रत्येकमेको विद्वान् च प्राकृत भाषायाश्चापि एकः विद्वान् महर्षि बादरायण व्यास सम्मानेन बहुमानिताः अवसरेस्मिन् नाना विद्वद्भिः संस्कृत भाषा साहित्य अध्ययनादि विषये स्वीय विचाराः प्रकटिताः प्रोफेसर राधा वल्लभ त्रिपाठी प्रत्यपादयत् यत् भारतस्य प्रगत्यै संस्कृत प्रचार प्रसारः अपरिहार्यः राष्ट्रीय संस्कृत संस्थानं संस्कृत शिक्षायाः विश्वस्मिन्नपि विश्वे सर्वोच्च संस्था वर्तते तस्या शास्त्र परंपराया नवीनेन विज्ञानेन सह संयोजनार्थं च अत्र नवीनाः उपक्रमाः विधीयन्ते राष्ट्रीय संस्कृत संस्थाने कार्यं कुरुता मया अत्यन्तं संतोषम् अवापि यत् संस्कृतस्य या पताका अस्मिन् वर्तमानकाले दोधूयते सा अस्माभिः प्रत्यक्षम् अत्र अवलोक्यते पुदुचेरी प्रदेशे संस्कृताध्ययनरतः फ्रांस देशीयो विद्वान् फ्रांस्वा ग्रिमाल व्यज्ञापयत् यदसौ विगत त्रिंशत् वर्षावधितः भारते संस्कृत सेवारतोऽस्ति गुरुकुल पद्धतिम् अनुकुर्वद्भिश्च संस्कृत पण्डितैः सह संस्कृत वाङ्मयस्य प्रगाढ संशोधन रतोऽस्ति And as you know, Sanskrit is very close to Latin and Greek. मौलिक संस्कृताध्ययन परंपरायां गुरुकुल पद्धत्यां वृत्तिमाचरन् श्री वी कृष्णमूर्ति घनपाठिकल प्रावोचत् यत् संस्कृत वाङ्मयस्य अध्ययनार्थं सनातनी गुरुकुल पद्धतिरेव साम्प्रतमपि उपयुक्ता अस्ति संस्कृत प्रचार प्रसारार्थं सर्वैरेव सर्वस्तरेषु प्रयतनीयम् इति तेन प्रतिपादितम् युवा विद्वान् डॉक्टर माधव जनार्दन रटाटे अपि संस्कृत भाषां सकलानामेव विषयाणाम् अध्ययनार्थम् उपयुक्तां वर्णितवान् सममेव प्राकृत भाषायै एको विद्वान् अरबी भाषार्थं विद्वद्वयं फारसी भाषार्थं एका विदुषी चापि अद्यैव राष्ट्रपति सम्मान प्रमाणपत्र प्रदानेन बहुमानिताः संस्कृताभिवृद्धये भूयो भूय कृतश्रमाणां ज्ञान वृद्ध विदुषां संख्या क्रमशः अपक्षीयमाणा एव लक्ष्यते एवं सति भारतस्य राष्ट्रपति द्वारा एवं विध विदुषां सम्मानालंकरणं नूनं बालेभ्यः युववर्गाय च भाषा प्रचोदनाय प्रोत्साहकं सेत्स्यति छायांकनकार पूरण जोशी सहकृता मंगला कवठेकरः संस्कृत वार्ताः डीडी न्यूज नवदिल्ली मलयालम भाषायाः सुख्यात कविः यूसुफ अली केचरी कोच्ची नगरे विगत शनिवासरे दिवंगतः माझा इति चलचित्रस्य कृते संगीत रचनार्थम असौ राष्ट्रीय पुरस्कारेण सभाजितः आसीत् हरिनामथेयम् भवभयसागर तरणोपायम् शाश्वतमृत मृत्युञ्जयम् शाश्वत मृत्युञ्जयम् ज्ञेयम् हरिनामधेयम् भवभयसागर तरणोपायम् भवभयसागर तरणोपायम् शाश्वत मृत्युञ्जयम्
अनेन सह एव सम्पन्नताम् आप्नोति संस्कृत वार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।